श्री गुरुभ्यो नमः। उपमंचं विराजमानेभ्यः भजनानंद स्वामिचरणेभ्यः मम सश्रद्धं प्रणामाः। पूज्येभ्यः आत्मप्रियानंद स्वामिचरणेभ्यः जपसिद्धानंद स्वामिचरणेभ्यः सादरं प्रणामाः। अन्येभ्यः आचार्येभ्यः श्रोतृवर्गेभ्यश्च ब्रह्मचारिभ्यश्च यथायोग्यं प्रणामादिकं विनिवेदयामि। संस्कृत सप्ताहम् उपलक्ष्य समायोजिते अस्मिन् अनुष्ठाने आवयोः प्रतिपाद्यमानः विषयः अस्ति वेदापौरुषेयत्वम्। अर्थात् वेदः किं पौरुषेयः आहोस्वित् अपौरुषेयः इति विषयः आवाभ्यां प्रस्तूयते। प्रथमं वेदः कः यमादाय अयं पौरुषेयत्वापौरुषेयत्वविचारः प्रवर्तमानः इति प्रश्नः स्वाभाविकः। प्रसिद्धं लक्षणमस्ति प्रत्यक्षेणानुमित्या वा यस्तुपायो न विद्यते एनं विदन्ति वेदेन तस्माद् वेदस्य वेदता। अर्थात् सुखं मे अस्तु अनिष्टं दुःखं मे मा भूत् इति वासनया सर्वेपि पुरुषाः तदुपायेषु प्रवर्तन्ते। तत्र इष्टप्राप्ति अनिष्टपरिहारयोः अलौकिकम् अर्थात् प्रत्यक्षादि प्रमाणान्तरेण अनुपलभ्यमानम् उपायं यः वेदयति ज्ञापयति सः वेदः। स च धर्मब्रह्मणोः प्रमाणभूतः। अयं वेदः सर्वथा अपि अप्रामाणिकः इति चार्वाकानां बौद्धानां च पक्षः वर्तते। त्रयो वेदस्य कर्तारः भण्डधूर्तनिशाचराः इत्यादि चार्वाकानां वादः लोके नितरां प्रसिद्धः। अपरे दार्शनिकाः वेदस्य प्रामाण्यम् अङ्गीकुर्वन्ति। तत्रापि द्वौ मार्गौ वर्तेते। केचन दार्शनिकाः पौरुषेयत्वात् अर्थात् पुरुषविशेषः ईश्वरः तत्कृतत्वाद् वेदः प्रमाणभूतः इति अङ्गीकुर्वन्ति। अन्ये केचन वेदः अपौरुषेयः स्वतः एव प्रमाणभूतः इति वदन्ति। स्वतःप्रामाण्यं नाम वेदस्य तत्र प्रदीपदृष्टान्तः प्रदीयते। प्रदीपः यथा आत्मानं प्रकाशयितुं प्रदीपान्तरं नापेक्षते तद्वद् वेदः अपि स्वप्रतिपाद्ये अर्थे प्रमाणं भवितुं प्रमाणान्तरं नापेक्षते। इदमेव वेदस्य स्वतःप्रामाण्यम्। अनयोः पक्षयोर्मध्ये कतरः युक्ततरः इति चेत् वेदः पौरुषेयः इत्येव पक्षः युक्ततरः इति मम प्रतिभाति। यतोहि वबरः प्रावाहणि रकामयत कुसुरविन्द औद्दालकी रकामयत इत्यादौ जननमरणवन्तः वेदार्थाः श्रूयन्ते। प्रावाहणिः नाम प्रवहणस्य अपत्यं पुमान् कश्चित् पुरुषविशेषः। एवं औद्दालकीः इति शब्दस्यापि उद्दालकस्य अपत्यं पुमान् इति अर्थः। एवं सति प्रावाहणिप्रभृतेः जन्मनः प्राक् अयं वेदभागः भूतपूर्वः इति वक्तुं न शक्यते। अर्थात् अवश्यमेव प्रावाहणिप्रभृतेः जन्मनः परं केनचित् पुरुषेण सः वेदभागः रचितः इति कल्पनं युक्ततरं भाति। तस्मात् वेदः पौरुषेयः इति मम मतिः। श्री गुरुभ्यो नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। संस्थायाः सहाध्यक्षपादेभ्यः भजनानन्दस्वामिभ्यः नमस्कारान् विनिवेद्य आत्मप्रियानन्दस्वामिभ्यः जपसिद्धानन्दस्वामिभ्यश्च प्रणामान् विनिवेद्य अन्यांश्च आचार्यान् प्रणम्य सहवयस्केभ्यश्च अभिनन्दनानि उक्त्वा इदानीं स्वमतत्वेन अभिप्रेतम् उपस्थापयामि। तत्र वेदापौरुषेयत्वम् इति पक्षः मया उपस्थापनीयः। अत्र एतैः महोदयैः वेद
पौरुषेयत्वं स्वीक्रियते इति प्रतिज्ञातमस्ति। तत्र प्रथमतः यः आक्षेपः कृतः वेदपौरुषेयत्वं कुतः स्वीकर्तव्यम् इत्युक्तौ नामानि श्रूयन्ते अतः स्वीकर्तव्यम् इत्युक्तम्। यतः नामानि श्रूयन्ते विशिष्य तस्मात् केनचित् तदूर्ध्वं जातेन वा तत् समानकालीनेन वा वेदाः निर्मिताः सन्ति इति ज्ञायते इत्युक्तम्। किन्तु भवद्भिः सर्वैः इदं ज्ञातव्यमस्ति, तत्र त्रयः पक्षाः। वेदापौरुषेयत्वम् इत्युक्ते वेदाः केनचिदपि पुरुषेण न रचिताः इति सामान्यतः पक्षः। वेदपौरुषेयत्वम् इति एतेषां पक्षः। वेदाः नैव स्वीकर्तव्याः इति कश्चित् पक्षः। तर्हि एतेषां पक्षः अस्ति वेदाः पौरुषेयाः, पुरुषेण रचिताः। पुरुषः कः इति पृष्टं चेत् एते तत्र वदन्ति ईश्वरः सः पुरुषः। तार्किकाः तत्र वदन्ति ईश्वरः सः पुरुषः, अनन्तरं तत्रैव कथयन्ति ईश्वरः सर्वज्ञः। सर्वज्ञः इत्युक्तौ सर्वं जानाति, वर्तमानकालीनं, प्राक्कालीनं, भविष्यकालीनम्। इदानीं भविष्यकालीनमपि जानाति चेत् तत्र प्रावाहणिः वा भवतु अन्यः वा भवतु, सः परमागमिष्यति इति अयम् ईश्वरः जानाति खलु, सर्वज्ञः इति। तत्र एतैः विशिष्य वक्तव्यमासीत् कः पक्षः निराक्रियते, मीमांसकस्य वा वेदान्तिनः वा। यतोहि द्वयोः तत्र वेद अपौरुषेयत्वम् अस्ति। तत्र मीमांसा इति यदा उच्यते तदानीं पूर्वमीमांसा उत्तरमीमांसा इति भवति। पूर्वमीमांसायाम् ईश्वरेण निर्मितः इत्येव नाङ्गीक्रियते, उत्तरमीमांसायाम् ईश्वरेण निर्मितः इति अङ्गीक्रियते। तर्हि उत्तरमीमांसायां चेत् तदानीम् ईश्वरेण भविष्यत्कालीनज्ञानवता तादृशनामविशिष्टः सः वेदः रचयितुं शक्यते, तस्मिन् पक्षे च पौरुषेयत्वविवादः अन्यथा परिह्रियते इति एका युक्तिः अस्ति। एतेषां मते, पूर्वमीमांसकानां मते, वेदानाम् अपौरुषेयत्वम् एवं रूपेण प्रावाहणादिशब्दानां पञ्चतन्त्रादिरीत्या परिहर्तुं शक्यते। इत्युक्तौ पुरुषेण रचिताः इति कारणात् तत्र नाम आगतमिति न, तद् विनापि तत्र श्रद्धाविशेषः नास्ति। कथायां प्रतिपादनीयं यत् तत्त्वम् अस्ति तत् प्रतिपादनीयम्। अतः यत्किञ्चित् नाम स्वीकृत्य, प्रावाहणिः इति एकं नाम, तत्र वस्तुतः एतेषां विवेकानन्दस्वामिनां नाम अपि तत्र आनीतं चेत् तेन किमपि न भवति। तत्र विषयः प्रतिपादनीयः अस्ति, तदर्थं तत्र नाम आनीयते, तावदेव। तावन्मात्रेण वेदाः पुरुषेण रचिताः इति वक्तुं न शक्यते। अस्तु, तावन्मात्रेण न चेदपि तत्र काठक कालाप इत्यादि समाख्याः श्रूयन्ते खलु, तद्वशादपि वेदाः पौरुषेयाः इति अवगम्यते। तथा हि ताः समाख्याः किं निमित्ताः इति आलोचनीयम्। प्रवचननिमित्ताः ताः समाख्याः इति वक्तुं न शक्यते। प्रवचननिमित्ताः नाम कश्चित् वेदभागः केनचित् कठनामकेन महर्षिणा उपदिष्टः, अतः सः वेदभागः काठक इति समाख्या अभिधीयते। अथवा कस्यचित् वेदभागस्य कलापेन महर्षिणा प्रवचनं विहितं, तस्मात् तस्य वेदभागस्य कालापः इति समाख्या प्रसिद्धा इति वक्तुं न शक्यते। कुतः इति चेत् विशेषणं तावत् असाधारणो धर्मः भवति। प्रवचनकर्तृत्वं वा विशेषणधर्मः इति वक्तुं न शक्यते। यतोहि एकस्यैव वेदभागस्य अनेके प्रवक्तारः भवितुमर्हन्ति। सम्प्रति अपि लोके तथा दृश्यते। तस्मात् प्रवचननिमित्ता सा समाख्या इति वक्तुं न शक्यते। तर्हि किं निमित्ता वक्तव्यमिति चेत् कर्तृत्वनिमित्ता सा वक्तव्या। कर्तृत्वं तावद् वाक्यं प्रति एकस्य एव पुरुषस्य सम्भवति। एकस्य वाक्यस्य अनेके कर्तारः सन्ति इति असम्भवम्। तर्हि कः आशयः, यः वेदभागः कठेन महर्षिणा रचितः
तस्य काठकमिति समाख्या यश्च वेदभागः कलापेन महर्षिणा प्रणीतः तस्य काठकमिति समाख्या एवं तैत्तिर्यादि समाख्यासु अपि बोद्धव्यम् तस्मात् समाख्यावशात् तत्र वेदः पौरुषेयः इति अवगम्यते। महोदयः अत्रापि पूर्वं यद् मया उदाहृतं तदेव स्वीकर्तव्यं। कठः इति नाम वा भवतु, तत्र तु कथायां नामानि आसन्, अत्र तु वेदभागेन नाम। एवं वेदभागस्यैव। कुतः इत्युक्तौ तत्तत् नाम भवद्भिः यथा उक्तं तदेव वक्तव्यं, प्रवर्तकत्वमादाय वक्तव्यं। कुतः इत्युक्तौ अत्र यदा वयम् आगच्छामः स्वामिचरणैः, विवेकानन्दस्वामिचरणैः किञ्चित् उक्तमस्ति इति अस्माभिः उदाह्रियते। एवं तत् किम् इत्युक्तौ तत्काले तेषां कालीनाः ये अन्येपि आचार्याः तैरपि तत्काले तत् किं कथितमासीत्। अनन्तरं ये आगताः आचार्याः तैरपि तदुच्यते। एतेषां गुरवः परमहंसाः तैः एते उपदिष्टाः। किन्तु अस्माभिरागत्य किम् उच्यते? विवेकानन्दस्वामिभिः इदमुच्यते। इदानीं तद् विवेकानन्दस्वामिभिः उक्तम् इति भवद्भिः निर्धारणं कथं कर्तुं शक्यते इत्युक्तौ तत् परमहंसमहाराजैः किञ्चित् उक्तं, तद् विवेकानन्दस्वामिभिरपि उच्यते, अन्यैश्च आचार्यैः उच्यते, अनन्तरकालीनैः अपि उच्यते। किन्तु अस्माभिः किम् उच्यते? विवेकानन्दस्वामिभिः इदम् उक्तं। कुतः इत्युक्तौ तस्य अंशस्य, तस्य भागस्य, तस्याः विद्यायाः ते प्रवर्तकाः। तैः सर्वत्र सा विद्या, सः अंशः प्रचारितः अस्ति, प्रसारितः अस्ति। अतः अस्माभिः उच्यते विवेकानन्दस्वामिभिः इदम् उच्यते अथवा इदम् उक्तं। समानरीत्या सः आचार्यः तस्यां परम्परायां स्थित्वा तादृशशिष्यान् अध्याप्य तां शाखां विस्तारितवान्। अतः तस्य आचार्यस्य नाम्नि सा शाखा इति प्रवर्तकत्वमादाय योजयितुं शक्यते। तदर्थं तेनैव आचार्येण सा शाखा रचिता अस्ति इति न वक्तव्यम्। नाम प्रवचनातिशयः उच्यते भवतः। एवम् अवश्यम्। अन्यथा किं स्यात् इत्युक्तौ विवेकानन्दस्वामिभिः यदुक्तं ततः प्राक् परमहंसमहाराजैः तत् नोक्तमिति न, तैरपि उक्तमेव अस्ति। किन्तु तदेव तेषामेव तद्वचनं, स्वगुरोः वचनं तैः अग्रे प्रसारितं। प्रवर्तकत्वमादाय योजयितुं शक्यते। अस्तु, तथापि भवान् चिन्तयतु, वयं लोके यत्किञ्चित् वाक्यं प्रमाणमिति न वदामः, सत्यं खलु? मया किञ्चित् वाक्यम् उच्चारितं चेत्, यथा गङ्गातीरे वासः वैकुण्ठे वासः इति मया उच्यते चेत् भवता झटिति प्रश्नः क्रियते, केन उक्तमिदम् अथवा तत्र प्रमाणं किम्? मया उच्यते तव तटनिकटे यस्य निवासः खलु वैकुण्ठे तस्य निवासः इति शङ्कराचार्यैः उक्तं। भवता अङ्गीक्रियते। नाम यत्किञ्चित् वाक्यं प्रमाणं तु नास्ति, प्रमाणभूतेन पुरुषेण उक्तं वाक्यमेव प्रमाणं भवति, सत्यं खलु? तर्हि प्रमाणभूतेन पुरुषेण इत्युक्तौ आप्तेन कश्चित् पुरुषेण उक्तं चेत् तदेव वाक्यं प्रमाणमस्ति। तथा सति वेदः उत्पद्यते इति अवश्यम् अङ्गीकर्तव्यम्। अन्यथा तत्र प्रमाणभूतः कश्चित् पुरुषः आप्तः कश्चित् लब्धुं न शक्यते। तेन वेदस्य प्रामाण्यं साधयितुं न शक्यते। अस्तु, वेदस्य प्रामाण्यं मास्तु, तेन का क्षतिः इति उच्यते चेत् वेदप्रामाण्यवादिभिः यैः प्रतिपादितानि अनुष्ठानानि अनुष्ठीयन्ते तत्र तेषां प्रामाण्यबुद्धिः नागच्छेत्। उपासनं वा यज्ञादिकं वा, तत्र उपासनया इदं फलं लभ्यते, यज्ञादिकर्मभिः स्वर्गादिलोकः लभ्यते इत्यादि विषयेषु तेषां प्रामाण्यबुद्धिः नागच्छेत्। अतः अवश्यमेव वेदः उत्पद्यते इति अङ्गीकर्तव्यम्। उत्पद्यते चेत् वेदं प्रति कर्ता कः इति विचारणीयम्। अस्माकं मते ईश्वरस्य उत्पद्यमानं सर्वं पदार्थजातं प्रति कारणत्वं, साधारणकारणत्वम् अङ्गीक्रियते। तथा च पुरुषः ईश्वरः, पुरुषविशेषः ईश्वरः, सः वेदं रचयति, निर्माति नाम सः वेदम् उपदिशति इत्यर्थः। तर्हि स च ईश्वरः सर्वज्ञः। सर्वज्ञत्वात् भ्रमप्रमादादयः ये दोषाः पुरुषे सम्भवन्ति, लौकिके पुरुषे,
ते दोषाः ईश्वरे न सन्ति अतः वेदेऽपि ते दोषाः नागच्छन्ति इति निर्दुष्टत्वात् वेदस्य प्रामाण्यमपि रक्षितं भवति। महोदयः, इदं भवद्भिः यदुच्यते तत्र प्रथमतः मम एकः प्रश्नः अस्ति। ईश्वरेण वेदाः रचिताः इत्युच्यते, ईश्वरश्च सर्वज्ञः इत्युच्यते। तत् ईश्वरस्य सर्वज्ञत्वं कथं ज्ञातम् इत्युक्तौ वेदेन उक्तं, इदं कथं सम्भवति? पश्यतु, ईश्वरः अनुमानान्तरेण सिद्ध्यति, क्षित्यङ्कुरादिकं कर्तृजन्यं कार्यत्वात्। तर्हि इदं तर्हि जातम् ईश्वरे सिद्धे तदुच्चारितं वेदमपि सिद्धं भवति। तर्हि इदानीं किं जातं? भवद्भिः कल्पनया ईश्वरः सर्वज्ञः स्वीकृतः। कल्पना नाम तत्र अनुमानम्। अनुमानं सत्यम्, अनुमानेन एव ईश्वरः सर्वज्ञः इति अस्माभिः अङ्गीकृतः। अनुमानेन ईश्वरस्य सर्वज्ञत्वं साधनीयम् इत्युक्तौ वेदकर्तृत्वेन साधनीयम्। एवं खलु? तदेव। तत्रैव इदानीं विचारः अस्ति। वेदस्य कर्ता ईश्वरः अस्ति वा नास्ति वा? इदानीं अस्ति एव, तत्र वेदे एव तस्य निश्वसितं, यस्य निश्वसितम् एतद् ऋग्वेदः इति श्रुतिः अस्ति, अथवा तस्माद् यज्ञात् सर्वभूतः ऋचः सामानि जज्ञिरे छन्दांसि जज्ञिरे इति पुरुषसूक्ते उच्यते। तर्हि वेदः एव वेदकर्तृत्वेन ईश्वरं स्मरति। तत्र किम् अस्ति? इमानि यानि वाक्यानि सन्ति, एतेषां वाक्यानां कुत्र तात्पर्यम् अस्ति इति ज्ञातव्यम्। तात्पर्यं यथा कथञ्चित् ज्ञातुं न शक्यते। तात्पर्यलिङ्गानि षट् निर्धारितानि सन्ति, ततः अधिकानि न लभ्यन्ते, ततः न्यूनानि न सन्ति। तैः तात्पर्यलिङ्गैः अस्मिन्नेव अर्थे अस्य वाक्यस्य तात्पर्यमस्ति इति निर्णीतं चेत् तस्मिन् अर्थे तद्वाक्यं प्रमाणमिति वक्तव्यम्। सामान्यतस्तु यद्यहं पूर्वमीमांसारीत्या वदामि, तर्हि सिद्धबोधकानि यानि वाक्यानि सन्ति तेषां प्रसिद्धार्थबोधकत्वेन प्रामाण्यं नास्ति, विधिवाक्यानामेव प्रामाण्यमस्ति। अतः तेषां वाक्यानाम् ईश्वरस्य श्वासरूपं वा अथवा तत्र ईश्वरस्य श्वासरूपेण ततः तत् शरीराद्वा अथवा ततः अप्रयत्नेन इमे वेदाः जाताः इत्यत्र तात्पर्यं नास्ति। तत्र वेदानां स्वतः प्रामाण्यमस्ति। तत्र च परैः ईश्वरः सर्वज्ञः स्वीकृतः अस्ति। तत् सम्बन्धितया वस्तुतः किमस्ति? ईश्वरः सर्वज्ञः मया स्वीकर्तव्यः इति नास्ति। भवता ईश्वरः कश्चित् स्वीकृतः सर्वज्ञः, तत्सम्बन्धितया तत्कथनस्य इदानीं वस्तु ईश्वरेण कथितम् इत्युक्तौ किम्? ईश्वरेण कथितं तावदेव। ईश्वरः तद् रचितवान् इति नास्ति। तत्सम्बन्धितया तस्य प्रामाण्यं मया भवते उपपादयितुं शक्यते। वस्तुतस्तु अयं सर्वोपि प्रपञ्चः अस्ति, वेदाध्ययनं सर्वं किञ्चित् अध्ययनपूर्वकं गुर्वध्ययनपूर्वकमेव भवति। इदम् अस्माभिः एतत् काले दृश्यते। अतः इतः पूर्वं यद्यदध्ययनमासीत् सर्वस्यापि पूर्वं किञ्चित् अध्ययनम् अस्ति। अतः प्रथमतः अस्य पुरुषस्य अध्ययनं जातमस्ति इति भवता निर्धारयितुं न शक्यते। यतोहि अस्य जातमिति यदा भवता उच्यते तदा अहं पुनः प्रक्ष्यामि तस्य कथं जातमिति। तदा भवता पुनः वक्तव्यम् अस्य गुरुः अयं, तर्हि तद्गुरोः कथं जातम् इति परम्परया अनादिप्रवाहात् इदं वेदाध्ययनं प्रवाहतः गच्छदेव अस्ति। अतः प्रथमम् अध्ययनम् इति कञ्चित् वक्तुं न शक्यते। प्रथमम् अध्ययनं यदि वक्तुं शक्येत तर्हि तस्य उत्पत्तिः जाता अस्ति इति वक्तुं शक्येत, तत् नास्ति। अत एव तत्रैव शास्त्रेषु न हि अनीदृशं जगत् कदाचिदपि इति उच्यते। अनीदृशम् इत्यस्य कः आशयः इत्युक्तौ सर्वदा अस्ति एव, प्रवाहतः भवति। अतः प्राथम्यं वक्तुं न शक्यते। यस्मात् प्राथम्यं वक्तुं न शक्यते? उत्पत्तिः तस्यैव भवति। आदिः इति यस्य उच्यते, आदिः इत्येव न लभ्यते, तर्हि उत्पत्तिः कस्य वक्तव्या? अतः अपौरुषेयत्वं स्वीकर्तव्यमेव भविष्यति। अन्येपि चेत् प्रश्नाः भवन्ति अत्र, ते सर्वेपि प्रश्नाः तदा तदा तत्र ये आचार्याः वेदस्य अपौरुषेयत्वं सम्पादयन्ति तेषां कृते मम प्रश्नः,
भवता इदानीं यत् प्रतिपादितं तद्भवति ज्ञानम् अनादि तस्मात् तत् अपौरुषेयम् इति उच्यते खलु। ज्ञानमेव वेदपदेन तत्र भवन्तः ज्ञानमेव स्वीकृतवन्तः खलु। महाराजः तत्र पक्षद्वयमस्ति। अत्र मीमांसकैरेव वेदापौरुषेयत्वम् उच्यते। तत्र पूर्वमीमांसकाः इत्युक्तौ इदानीं मीमांसकत्वेन ये प्रसिद्धाः, उत्तरमीमांसकाः वेदान्तिनः। अस्तु तत्र वेदान्तिनां मते तु वस्तुतः पौरुषेयत्वं स्वीक्रियते। स्वीक्रियते तत् शास्त्रयोनित्वात् इति शास्त्रयोनित्वात् इति तत्र सूत्रम्। उक्तम्। पूर्वमीमांसकानां इदम् अपौरुषेयत्वमेव वक्तव्यं, पौरुषेयत्वं न वक्तव्यं। तत्र कस्य इदानीम् अनादिता, कस्य च नित्यता इत्युक्तौ वर्णस्य नित्यता स्वीकृता अस्ति। वर्णस्य न ज्ञानस्य, किन्तु वर्णस्य। अस्तु ज्ञानस्य तु अनित्यता अस्ति। ज्ञानं तु उत्पद्यते नश्यति, वर्णः यः अस्ति यतोहि ज्ञानम् उत्पद्यते नश्यति च यतोहि इति केषां मतं वेदान्तिनां पूर्वमीमांसकानाम् अस्मन् मते एव आत्मस्वरूपं ज्ञानम् तर्हि अस्ति। भवन्तः पूर्वमीमांसकमतं स्वीकृतवन्तः न अत एव मया उक्तम्, एतैः यः आक्षेपः कृतः सामान्यतः वेदापौरुषेयत्व इति पक्षे कृतः, तत्र वेदान्तिनः पूर्वमीमांसकाः उभयोरपि पक्षः मया आनीतः अस्ति। विशिष्य अयम् आक्षेपः पूर्वमीमांसकं प्रत्येव इति नास्ति, उभयत्रापि भवति। यतोहि अपौरुषेयत्वं किञ्चित् अपौरुषेयत्वं वेदान्तिभिरपि उच्यते। तर्हि तत्र भवति चेत् प्रत्यक्षेनानुमित्या वा यस्तुपायो न विद्यते इति उच्यते खलु। तद् गृहीतं चेत् पुराणेषु अपि स्वर्गादिगमनादिकं तर्हि दृश्यते। पुराणं तु खलु पौरुषेयं, तर्हि तत् पौरुषेयं तत्रापि प्रत्यक्षेन अनुमित्या यत् न गृह्यते तत् तत्र प्रतिपाद्यते इति कृत्वा, यथा वेदे प्रतिपाद्यते तथा पुराणेषु प्रतिपाद्यते इति कृत्वा तद् पुनः पञ्चमं वेद इति गृह्यते खलु। एवं गृह्यते चेत् तर्हि तत् वेदः पौरुषः तथा गृह्यते चेत् एवम् आगच्छति खलु। महाराजैः सम्यगेव तत्र अनुमानप्रयोगः एव आनीतः। इत्युक्तौ यथा एवम् एतेषाम् इदानीं पौरुषेयत्वम् अस्ति, तथा अन्येषामपि वेदानामपि पौरुषेयत्वं स्यात्। किन्तु महाराजः तत्र इदमस्ति, मूलं किमस्ति इत्युक्तौ पुराणानामपि पौरुषेयत्वं स्वीकृतमस्ति, किन्तु पुराणानां स्वतः प्रामाण्यं न स्वीकृतं। स्वतः प्रामाण्यं नास्ति इत्युक्तौ पुराणान्येव मूलप्रमाणानि इति नास्ति। पुराणैः स एव अर्थः प्रतिपाद्यमानः यः अस्ति, यः वेदेन प्रतिपाद्यमानः अस्ति। अतः अनधिगतः अर्थः न प्रतिपाद्यते पुराणैः, अधिगतः एव अर्थः प्रतिपाद्यते। प्रत्यक्षेण अनुमित्या वा यस्तु अर्थः अनवगतः सः इदानीम् अपौरुषेण अनेन वेदेन प्रतिपादनीयः अस्ति इत्युक्तं। वेदेन यदा सः अर्थः उपस्थाप्यते, प्रतिपाद्यते, तदानीं प्रमाणान्तरं नास्ति। किन्तु पुराणेन यदा प्रतिपाद्यते तत् प्रत्यायकं, तद् बोधकं वेदवाक्यं तिष्ठति। इदमस्ति वेदवाक्यम् अधीत्य पुराणे तल्लिखितम्। अस्तु सम्यक्। तत्र एवं सति वेदविषये अपराविद्या इति कथम् उक्तं? तत्र अपराविद्या अपौरुषेयत्वम् अपराविद्या कथं भवति? महाराजः अपरत्वं तत्र कमंशमादाय अस्ति इत्युक्तौ तत्र इदानीं कर्मकाण्डमादाय इदमुक्तं। श्रुतिवाक्यमेव न तदेव श्रुतिवाक्यमेव अस्ति। श्रुतिवाक्यम् इत्यत्रापि यदा विचारः, वस्तुतस्तु इदानीं तत्र अहं महाराजानां विषये किं पार्श्वे वदामि, तत्र प्रश्नः कया रीत्या अस्ति, वेदान्तपक्षे अस्ति वा मीमांसापक्षे अस्ति वा? पक्षानि इदमुक्तं श्रुतिषु। तत्र परा अपराविद्या, ऋग्वेदादि अपराविद्या इति वेद एव वदति। एवं वेद एव वदति अहम् अपराविद्या एव। तत् कुतः एवं वदति? अपराविद्या नश्यति। वेदः नश्यति वा? नश्यति, स्वीक्रियते। किम् अस्ति? वेदानां नित्यता अत्रापि विशेषः अस्ति। अपौरुषेयत्वं नाशो अपि भवति वा? अस्ति महाराजः। तत्र कुतः उक्तम् इत्युक्तौ वेदस्य नाशः इत्युक्तौ वाक्यसमूहस्य नाशः अस्ति। वेदस्य न अपौरुषेयता अनादिता इत्युक्तौ नैव उत्पन्नमित्यंशेन
सः प्रवाहः अनादिः अस्ति, प्रथमतया वेदः कदा आगतः इति वक्तुं न शक्यते। तस्मिन् अंशे एव अनादिता उक्ता अस्ति। एवं रूपेण वाक्यसमूहस्य नाशः उत्पत्तिस्तु अस्ति। प्रवाहतया संसारोपि संसारनित्यमेव। अत एव न हि अनीदृशं जगत् कदाचिदपि, अत एव तैः उक्तं प्रवाहतः संसारस्यापि अनादिता अस्ति। अत एव वेदस्य नित्यत्वं नाम वैजात्याभावः इति उच्यते। एवं नाशो नास्ति इति अर्थः, वैजात्यं नास्ति। अत्र उभौ अपि शोधकर्तारौ सम्यक् उपस्थापितवन्तौ। एकं विषयं स्मारयितुम् इच्छामि। तत्र काठक कालाप इत्यादिषु वस्तुतः वैयाकरणानामपि एवं स्थितिरस्ति। तत्र प्रोक्तम् इति अधिकारसूत्रेण प्रत्ययः, तत्र प्रोक्तम् इत्यस्य प्रथमप्रकाशकः इत्येव अर्थः स्वीक्रियते। अतः अपौरुषेयत्वं तिष्ठति इति। अत एव इदं तत्र एव आनीतम् अस्ति। कर्तृत्वं प्रोक्तृत्वम् इति नास्ति। तपसा लेभिरे पूर्वम् एवमेवम् अस्ति। महाराजेभ्यः नमस्कारः। सर्वेभ्यः नमस्कारः।